रामरक्षां पठेत्ताद्यां पापगणैः सर्वकामनां शिरो मे राघवा पातु पालं सदर्पाकजा कौशल्ययजसं पातु विश्वामित्रप्रियासुतम् धारणं पातु मदर्शाता मुखं भौमि युवां विद्यानिधिः पातु कण्ठं भरतवन्दितः चन्द्रौ दिव्यायुधा पातु हृदौ नरेन्द्रकारुकः करौ सीतापतिः पातु हृदयं जामदभ्यजित् सन्ध्यं पातु भरध्वन्दे नाभ्युञ्जाम्बपदाश्रयः सुग्रीवेशाकटी पातु गर्भिणी हनुमन्त्रगुरुरघोत्तमः पातु रक्षाकुलविनाशकः जानुनी चेतिकृतपादो जङ्घे तदौकान्तका पादौ विवेकणश्रीला पातु रामो एतां रामबलोपेतां रक्षां यः सुकृते पदे सत्यायुः पुत्री विजयी विजयी भवे पातालभूतलव्योम चारिणश्चिन्मचारिणः तदृष्टवक्षे रक्षितं रामनामहि रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् करुणाविद्यते जगज्जैतैकमन्त्रेण रामनामाभिरक्षितं जाग्रन्थे धारे तस्या करस्ता सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरे अव्याताव्या सर्वत्र जगते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामरा सदार्जितवान् राधा प्रबुद्धोदोषिकः आरामाकल्पवृत्ताणां विरामाशकरामराम् अविरामविलोकानां रामीमान्तरं करुणौरोकसम्पन्नो सुकुमारौ महाबलौ ौ तापसौ ब्रह्मचारिणौ सर्वतत्त्वानां श्रेष्ठौ सर्वधनुस्मतां रक्षाकुलिनहन्तारौ आत्मसज्जवनुता विशिष्टता रक्षणायमरामलक्ष्मणा वग्रता पतिपदे कवची खड्गे शापबाणधरो युवा गच्छन् मनोरथां गच्छ रामापालक्ष्मणः शूरो लक्ष्मणावेद्यो यज्ञेशा पुराणपुरुषोत्तमः जानकी वल्लभाीमान् इत्येतानि जपन्नित्यं मदभक्ता श्रद्धयान्वितः